जय जय श्री सुदर्शन इदि गरुड़ पंचाशत् स्टेप 1 श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि अंगेष्वानन्दमुख्यश्रुतिशिखर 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 मिलद्दण्डकं गण्डपूर्वं मिलद्दण्डकं गण्डपूर्वं मिलद्दण्डकं गण्डपूर्वं प्रागेवाभ्यस्य षट्सु प्रतिदिशं प्रागेवाभ्यस्य षट्सु प्रतिदिशं प्रागेवाभ्यस्य षट्सु प्रतिदिशं अनघम्यस्तशुद्धास्त्रबन्धाः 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 पक्षिव्यत्यस्तपक्षिद्वितयमुखपुट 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 प्रस्फुटोदारतारं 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 मन्त्रं गारुत्मतं तं हुतवः दयिता मन्त्रं गारुत्मतं तं हुतवः दयिता मन्त्रं गारुत्मतं तं हुतवः दयिता शेखरं शीलयामः शेखरं शीलयामः शेखरं शीलयामः वेदस्वार्थाधिरूढो बहिरबहिः वेदस्वार्थाधिरूढो बहिरबहिः वेदस्वार्थाधिरूढो बहिरबहिः अभिव्यक्तिम् अभ्येति यस्याम् अभिव्यक्तिम् अभ्येति यस्याम् अभिव्यक्तिम् अभ्येति यस्याम् सिद्धिः सांकर्षणी सा परिणमति यया सिद्धिः सांकर्षणी सा परिणमति यया सिद्धिः सांकर्षणी सा परिणमति यया सापवर्गत्रिवर्गा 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 प्राणस्य प्राणम् अन्यं प्रणिहितमनसः प्राणस्य प्राणम् अन्यं प्रणिहितमनसः प्राणस्य प्राणम् अन्यं प्रणिहितमनसः यत्र निर्धारयन्ति यत्र निर्धारयन्ति यत्र निर्धारयन्ति प्राची सा ब्रह्मविद्या प्राची सा ब्रह्मविद्या प्राची सा ब्रह्मविद्या परिचितगहना पातु गारुत्मतीनः परिचितगहना पातु गारुत्मतीनः परिचितगहना पातु गारुत्मतीनः
नेत्रं गायत्रमूचे त्रिवृदिति च शिरः नेत्रं गायत्रमूचे त्रिवृदिति च शिरः नेत्रं गायत्रमूचे त्रिवृदिति च शिरः नामधेयं यजूंषि नामधेयं यजूंषि नामधेयं यजूंषि छन्दांस्यङ्गानिधिष्ण्यात्मभिः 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 अजनिशफैर्विग्रहो वामदेव्यम् अजनिशफैर्विग्रहो वामदेव्यम् अजनिशफैर्विग्रहो वामदेव्यम् यस्य स्तोमात्मनोऽसौ यस्य स्तोमात्मनोऽसौ यस्य स्तोमात्मनोऽसौ बृहदितरगरुत्तादृशां नातपुच्छः बृहदितरगरुत्तादृशां नातपुच्छः बृहदितरगरुत्तादृशां नातपुच्छः स्वाच्छन्द्यं नः प्रसूताम् स्वाच्छन्द्यं नः प्रसूताम् स्वाच्छन्द्यं नः प्रसूताम् श्रुतिशतशिखराभिष्टुतात्मा गरुत्मान् श्रुतिशतशिखराभिष्टुतात्मा गरुत्मान् श्रुतिशतशिखराभिष्टुतात्मा गरुत्मान् योऽयं धत्ते स्वनिष्ठं वहनमपि वरः योऽयं धत्ते स्वनिष्ठं वहनमपि वरः योऽयं धत्ते स्वनिष्ठं वहनमपि वरः स्पर्शितो येन यस्मै स्पर्शितो येन यस्मै स्पर्शितो येन यस्मै यस्माद्यस्याहवश्रीर्विदधति भजनम् यस्माद्यस्याहवश्रीर्विदधति भजनम् यस्माद्यस्याहवश्रीर्विदधति भजनम् यत्र यत्रेति सन्तः यत्र यत्रेति सन्तः यत्र यत्रेति सन्तः प्रायो देवः स इत्थं प्रायो देवः स इत्थं प्रायो देवः स इत्थं हरिगरुडभिदा कल्पितारोहवाः हरिगरुडभिदा कल्पितारोहवाः हरिगरुडभिदा कल्पितारोहवाः स्वाभाव्यस्वात्मभव्यः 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 प्रदिशतु शकुनिर्ब्रह्म स ब्रह्मतां नः प्रदिशतु शकुनिर्ब्रह्म स ब्रह्मतां नः प्रदिशतु शकुनिर्ब्रह्म स ब्रह्मतां नः एको विष्णोर्द्वितीयस्त्रिचतुरविदितम् एको विष्णोर्द्वितीयस्त्रिचतुरविदितम् एको विष्णोर्द्वितीयस्त्रिचतुरविदितम् पञ्चवर्णीरहस्यम् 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 षड्गुण्यस्मेरसप्तस्वरगतिः षड्गुण्यस्मेरसप्तस्वरगतिः षड्गुण्यस्मेरसप्तस्वरगतिः
अणिमाद्यष्टसम्पन्नवात्मा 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 देवो दर्वीकरारिर्दशशतनयन देवो दर्वीकरारिर्दशशतनयन देवो दर्वीकरारिर्दशशतनयन अरातिसाहस्रलक्षैः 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 विक्रीडत्पक्षकोटिर्विघटयतु भयम् विक्रीडत्पक्षकोटिर्विघटयतु भयम् विक्रीडत्पक्षकोटिर्विघटयतु भयम् वीतसङ्ख्योदयो नः वीतसङ्ख्योदयो नः वीतसङ्ख्योदयो नः सत्याद्यैः सात्वतादिप्रथितमहिमभिः सत्याद्यैः सात्वतादिप्रथितमहिमभिः सत्याद्यैः सात्वतादिप्रथितमहिमभिः पञ्चभिर्व्यूहभेदैः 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 पञ्चाभिख्यो निरुन्धन् पञ्चाभिख्यो निरुन्धन् पञ्चाभिख्यो निरुन्धन् भवगरलभवं प्राणिनां पञ्चभावम् भवगरलभवं प्राणिनां पञ्चभावम् भवगरलभवं प्राणिनां पञ्चभावम् प्राणापानादिभेदात् प्रतितनुमरुतः प्राणापानादिभेदात् प्रतितनुमरुतः प्राणापानादिभेदात् प्रतितनुमरुतः दैवतं पञ्चवृत्तेः दैवतं पञ्चवृत्तेः दैवतं पञ्चवृत्तेः पञ्चात्मा पञ्चधासौ पञ्चात्मा पञ्चधासौ पञ्चात्मा पञ्चधासौ पुरुष उपनिषद्घोषितस्तोषयेन्नः पुरुष उपनिषद्घोषितस्तोषयेन्नः पुरुष उपनिषद्घोषितस्तोषयेन्नः श्लिष्यद्भोगीन्द्रभोगे श्रुतिनिकरनिधौ श्लिष्यद्भोगीन्द्रभोगे श्रुतिनिकरनिधौ श्लिष्यद्भोगीन्द्रभोगे श्रुतिनिकरनिधौ मूर्तिभेदे स्वकीये मूर्तिभेदे स्वकीये मूर्तिभेदे स्वकीये वर्णव्यक्तिर्विचित्राः परिकलयति यः वर्णव्यक्तिर्विचित्राः परिकलयति यः वर्णव्यक्तिर्विचित्राः परिकलयति यः वक्त्रबाहुरुपादैः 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 प्राणः सर्वस्य जन्तोः प्रकटितपरम प्राणः सर्वस्य जन्तोः प्रकटितपरम प्राणः सर्वस्य जन्तोः प्रकटितपरम ब्रह्मभावः स इत्थं ब्रह्मभावः स इत्थं ब्रह्मभावः स इत्थं
अर्थम् क्लेशं छिन्दन् खगेशः क्लेशं छिन्दन् खगेशः क्लेशं छिन्दन् खगेशः सपदि विपदिनः सन्निधिः सन्निधत्ताम् सपदि विपदिनः सन्निधिः सन्निधत्ताम् सपदि विपदिनः सन्निधिः सन्निधत्ताम् अग्रे तिष्ठन्नुदग्रो मणिमुकुर अग्रे तिष्ठन्नुदग्रो मणिमुकुर अग्रे तिष्ठन्नुदग्रो मणिमुकुर इवानन्यदृष्टेर्मुरारेः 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 पायान्मायाभुजङ्गी विषमविषभयात् पायान्मायाभुजङ्गी विषमविषभयात् पायान्मायाभुजङ्गी विषमविषभयात् गाढमस्मान् गरुत्मान् गाढमस्मान् गरुत्मान् गाढमस्मान् गरुत्मान् क्षुभ्यत्क्षीराब्धिपातः सह भवगरल क्षुभ्यत्क्षीराब्धिपातः सह भवगरल क्षुभ्यत्क्षीराब्धिपातः सह भवगरल स्पर्शशङ्की सशङ्के स्पर्शशङ्की सशङ्के स्पर्शशङ्की सशङ्के छायां धत्ते यदीयां छायां धत्ते यदीयां छायां धत्ते यदीयां हृदि हरिहृदयारोह धन्यो मणीन्द्रः हृदि हरिहृदयारोह धन्यो मणीन्द्रः हृदि हरिहृदयारोह धन्यो मणीन्द्रः आहर्तारं सुधाया दुरधिगममहाचक्र आहर्तारं सुधाया दुरधिगममहाचक्र आहर्तारं सुधाया दुरधिगममहाचक्र दुर्गस्थितायाः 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 चेतारं वज्रपाने सह विबुधगणैः चेतारं वज्रपाने सह विबुधगणैः चेतारं वज्रपाने सह विबुधगणैः आहवे बाहुवेगात् आहवे बाहुवेगात् आहवे बाहुवेगात् विष्णौ सम्प्रीयमाने वरविनिमयतः विष्णौ सम्प्रीयमाने वरविनिमयतः विष्णौ सम्प्रीयमाने वरविनिमयतः विश्वविख्यातकीर्तिम् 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 देवं यासूतसासौ देवं यासूतसासौ देवं यासूतसासौ दिशतु भगवती शर्मदाक्षायणी नः दिशतु भगवती शर्मदाक्षायणी नः दिशतु भगवती शर्मदाक्षायणी नः वित्रासाद्वीतिहोत्रं प्रथमम् अधिगतैः वित्रासाद्वीतिहोत्रं प्रथमम् अधिगतैः
चित्रासाद्वीतिहोत्रं प्रथमम् अधिगतैः अन्तिके मन्दधाम्ना अन्तिके मन्दधाम्ना अन्तिके मन्दधाम्ना भूयस्तेनैव सार्धं भयभरतरलैः भूयस्तेनैव सार्धं भयभरतरलैः भूयस्तेनैव सार्धं भयभरतरलैः वन्दितो देववृन्दैः वन्दितो देववृन्दैः वन्दितो देववृन्दैः कल्पान्तक्षोभदक्षं कथमपि कृपया कल्पान्तक्षोभदक्षं कथमपि कृपया कल्पान्तक्षोभदक्षं कथमपि कृपया संक्षिपन्धामचण्डम् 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 भित्वाण्डं निर्जिहानो भवभयमिह नः भित्वाण्डं निर्जिहानो भवभयमिह नः भित्वाण्डं निर्जिहानो भवभयमिह नः खण्डयद्वण्डजेन्द्रः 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 क्षुण्णक्षोणीधराणि क्षुभित क्षुण्णक्षोणीधराणि क्षुभित क्षुण्णक्षोणीधराणि क्षुभित चतुरकूपारतिं यद्गरुन्ति चतुरकूपारतिं यद्गरुन्ति चतुरकूपारतिं यद्गरुन्ति तृट्यत्तारासराणि स्थपुटितविबुध तृट्यत्तारासराणि स्थपुटितविबुध तृट्यत्तारासराणि स्थपुटितविबुध स्थानकानि क्षिपेयुः स्थानकानि क्षिपेयुः स्थानकानि क्षिपेयुः पातालब्रह्मसौधावधिविहित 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 मुधावर्तनान्यस्मदार्तिम् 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 ब्रह्माण्डस्यान्तराले बृहति खगपतेः ब्रह्माण्डस्यान्तराले बृहति खगपतेः ब्रह्माण्डस्यान्तराले बृहति खगपतेः अर्भकक्रीडितानि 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 संविच्छस्त्रं दिशन्त्या सह विजयचमूः संविच्छस्त्रं दिशन्त्या सह विजयचमूः संविच्छस्त्रं दिशन्त्या सह विजयचमूः आशिषः प्रेषयन्त्या आशिषः प्रेषयन्त्या आशिषः प्रेषयन्त्या सम्बध्नन्त्या तनुत्रं सुचरितम् सम्बध्नन्त्या तनुत्रं सुचरितम् सम्बध्नन्त्या तनुत्रं सुचरितम् अशनं पक्कणं निर्दिशन्त्या अशनं पक्कणं निर्दिशन्त्या
अशनं पक्कणं निर्दिशन्त्या येनोऽस्मद्वैनतेयो नुदतु विनतया येनोऽस्मद्वैनतेयो नुदतु विनतया येनोऽस्मद्वैनतेयो नुदतु विनतया क्लिप्तरक्षाविशेषः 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 कद्रूसङ्केतदास्य क्षपनपनसुधा कद्रूसङ्केतदास्य क्षपनपनसुधा कद्रूसङ्केतदास्य क्षपनपनसुधा लक्षभैक्षं जिघृक्षुः लक्षभैक्षं जिघृक्षुः लक्षभैक्षं जिघृक्षुः विक्षेपैः पक्षतीनामनिभृतगतिभिः विक्षेपैः पक्षतीनामनिभृतगतिभिः विक्षेपैः पक्षतीनामनिभृतगतिभिः वादितव्यो मतूर्यः वादितव्यो मतूर्यः वादितव्यो मतूर्यः वाचालाम्भोधिवीचीवलयविरचित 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 आलोकशब्दानुबन्धः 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 दिक्कन्याकीर्यमाणक्षरदुडुनिकर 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 व्याजलाजाभिषेकः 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 नाकोन्माथाय गच्छन्नरकमपि समे नाकोन्माथाय गच्छन्नरकमपि समे नाकोन्माथाय गच्छन्नरकमपि समे नागहन्ता निहन्तु नागहन्ता निहन्तु नागहन्ता निहन्तु ऋक्षाक्षक्षेपदक्षो मिहिरहिमकर ऋक्षाक्षक्षेपदक्षो मिहिरहिमकर ऋक्षाक्षक्षेपदक्षो मिहिरहिमकर उत्तालतालाभिघाती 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 वेलावाः केळिलोलो विविधघनघटा वेलावाः केळिलोलो विविधघनघटा वेलावाः केळिलोलो विविधघनघटा कन्दुकाघातशीलः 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 पायान्नः पातकेभ्यः पतगकुलपतेः पायान्नः पातकेभ्यः पतगकुलपतेः पायान्नः पातकेभ्यः पतगकुलपतेः पक्षविक्षेपजातः पक्षविक्षेपजातः पक्षविक्षेपजातः
वातः पातालहेलापटः वातः पातालहेलापटः वातः पातालहेलापटः पटुरवारम्भसंरम्भधीरः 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 किं निर्घातः किमर्कः परिपतति दिवः किं निर्घातः किमर्कः परिपतति दिवः किं निर्घातः किमर्कः परिपतति दिवः किं समिद्धोऽयम् और्वः किं समिद्धोऽयम् और्वः किं समिद्धोऽयम् और्वः किं स्वित्कार्तस्वरार्द्रिर्ननु विदितम् किं स्वित्कार्तस्वरार्द्रिर्ननु विदितम् किं स्वित्कार्तस्वरार्द्रिर्ननु विदितम् इदं व्योमवर्त्मा गरुत्मान् इदं व्योमवर्त्मा गरुत्मान् इदं व्योमवर्त्मा गरुत्मान् आसीदत्याजिहीर्षत्यभिपतति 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 हरत्यत्तिहातातहाम्बेति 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 आलापोद्युक्तभिल्लाकुलजठरपुटः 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 पातु नः पत्रीनाथः पातु नः पत्रीनाथः पातु नः पत्रीनाथः आश्रिक्व्याप्तैरसृग्भिर्दुरुपशमतृषा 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 शातनी शातदंश्रा शातनी शातदंश्रा शातनी शातदंश्रा कोटिलोटत्करोटिविकट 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 कटकटारवघोरावतारा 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 भिन्द्यात्सार्धं पुलिन्द्या भिन्द्यात्सार्धं पुलिन्द्या भिन्द्यात्सार्धं पुलिन्द्या सपदि परिहृतब्रह्मका जिह्मगारेः सपदि परिहृतब्रह्मका जिह्मगारेः सपदि परिहृतब्रह्मका जिह्मगारेः उद्वेल्लद्भिल्लपल्ली निगरणकरणा उद्वेल्लद्भिल्लपल्ली निगरणकरणा उद्वेल्लद्भिल्लपल्ली निगरणकरणा पारणाकारणाम्नः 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 स्वच्छन्दस्वर्गिवृन्दप्रथमतममहोत्पात स्वच्छन्दस्वर्गिवृन्दप्रथमतममहोत्पात स्वच्छन्दस्वर्गिवृन्दप्रथमतममहोत्पात
निर्घातघोरः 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 स्वान्तध्वान्तं निरुन्ध्यात् स्वान्तध्वान्तं निरुन्ध्यात् स्वान्तध्वान्तं निरुन्ध्यात् धुतधरणिपयोराशिराशिविशारेः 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 प्रत्युद्यद्भिल्लपल्लिभटरुधिर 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 सरिल्लोलकल्लोलमाला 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 हालानिर्वेशहेलाहलहलबहुलः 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 हर्षकोलाहलो नः हर्षकोलाहलो नः हर्षकोलाहलो नः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।